उपनिषद पर्यन्तम् एव पठितम्। अद्य बृहदारण्यक उपनिषद विषये चर्चां करिष्यामः। बृहदारण्यक उपनिषद केन वेदेन सह संबंधित वर्तते छात्रः? शोभनं। तो बृहदारण्यकं कस्य ब्राह्मणस्य अथवा आरण्यकस्य भागविशेषः वर्तते? ब्राह्मणस्य शतपथ ब्राह्मणस्य एव अंशविशेषः बृहदारण्यकोपनिषदि इति भवति। बृहदारण्यकोपनिषद् बृहद् इदम् आदौ एतत् एषः ग्रन्थः ब्राह्मणविशेषः, ततः अक्षुर्णतया आरण्यकः आरण्यकमपि भवति, ततः पुनः न किञ्चित् परिवर्तनेन सह इदं ग्रन्थः उपनिषदपि भवति। त बृहदारण्यकोपनिषद् तत्र अत्र कति अध्यायाः सन्ति? षडध्यायाः तत्र आकारदृष्ट्या न केवलम् इयम् उपनिषद् बृहती वर्तते, अपि तु तत्त्वज्ञानदृष्ट्यापि उपनिषद् इयम् अतीव महत्त्वपूर्णा गम्भीरा च वर्तते। ब्रह्मज्ञानस्य तत्त्वोपदेशक्षेत्रे यथा प्राचीना तथा गम्भीरा इयम् उपनिषत्। तत्र अत्र षड् अध्यायाः सन्ति। तत्र प्रथमाध्यायस्य विषयः अत्र अस्याः उपनिषदः सर्वमान्यः उपदेष्टा तथा पथप्रदर्शकः उपदेष्टा तत्त्वज्ञानी महर्षि याज्ञवल्क्यः इति। याज्ञवल्क्यः अस्माभिः ज्ञायते, याज्ञवल्क्यः शुक्लयजुर्वेदस्य वाजिनी संहितायाः शुक्लयजुर्वेदस्य प्रारम्भः याज्ञवल्क्यतः एव सञ्जातः अस्ति। येन यथा वैशम्पायन यदा निराकृतः विद्या प्रत्यावर्तनार्थं, तदनन्तरम् आचार्यः याज्ञवल्क्यः स्वस्य मेधया स्वस्य तपसा एव साक्षात् सूर्यात् एव यं वेदं सम्प्राप्तवान् स एव वेदः शुक्लयजुर्वेदः इति नाम्ना प्रसिद्धः सञ्जातः इति अस्माभिः वेदानां शाखापाठसंहितासाहित्यपठनकाले एवम् अस्माभिः पठितम्। अयमेव याज्ञवल्क्यमहर्षिः, अस्याः उपनिषदः सर्वमान्यः कर्ता, सर्वमान्यः द्रष्टा, सर्वमान्यः उपदेष्टा इति वक्तुं शक्नुमः। त अस्याः उपनिषदः षडध्यायाः सन्ति। अध्यात्मविद्यायाः दार्शनिकतत्त्वस्य अध्यात्मशिक्षायाः इयम् उपनिषद् एका पथप्रदर्शिका भवति इति। तत् प्रथमाध्याये कः विषयः इति विषयदृष्ट्या चर्चां करिष्यामः। प्रथमाध्याये तत्र कः विषयः? प्रथमाध्याये अत्र प्रथमाध्याये षड् ब्राह्मणानि सन्ति, तदपि लिखतु। प्रथमाध्याये षड् ब्राह्मणानि सन्ति। ब्राह्मणनाम तत्र उपविभागविशेषं ब्राह्मणानि सन्ति। तत्र षड् ब्राह्मणानि सन्ति। तत्र षड् ब्राह्मणेषु यथा मृत्यु इति अथवा अयं लोकः मर्त्यलोकः इति नाम किमर्थम् अस्य लोकस्य? यतोहि अस्मिन् लोके सर्वे जनाः, सर्वे पदार्थाः, सर्वे प्राणिनः मरणशीलाः, क्षयशीलाः, नश्वराः, तदर्थम् एव अयं लोकः मर्त्यलोकः इति उच्यते। अतः सर्वं मृत्योः कवले कवलितं भवति इति, सर्वं मृत्योः अधीनम् इति विषयः अत्र वर्णितः अस्ति इति विषयः। ततः पुनः किं भवति? प्राणस्य ज्येष्ठत्वं श्रेष्ठत्वं, तत्र छान्दोग्यो प्राणस्य ज्येष्ठत्वं श्रेष्ठत्वं वर्णितमस्ति। प्राणस्य ज्येष्ठत्वं श्रेष्ठत्वं च वर्णितमस्ति।
कश्चित् ज्येष्ठः कथं भवति? किम् आधिक्येन ज्येष्ठं? छात्रः किम् अधिकं किं यदा अधिकं भवति तदा अयं जनः इदं पदार्थः अयं पदार्थः वा ज्येष्ठः इति वयं वदामः? वयसः अधिकः सः ज्येष्ठः। वयसः आधिक्येन ज्येष्ठत्वं लिखति अस्य वा आयुषः आधिक्येन वयसः आधिक्येन ज्येष्ठत्वम् आधिक्येन ज्येष्ठत्वम् मया पूर्वकक्षायाम् एव उक्तम् आसीत् यत् यदा कश्चित् जीवात्मा यः कश्चित् जन्म भवति कस्यापि शिशोः तत्र यदा सः गर्भमध्ये आगत्य संस्थापितः भवति तदा किं सर्वादौ आगच्छति? आत्मा एव सर्वादौ आगत्य तिष्ठति। आत्मनाशः आत्मनः छायारूपः प्राणः, अतः आत्मनाशः प्राणः आदौ एव आगच्छति। आत्मा यदथ उपाधि निरुपाधिकः तदर्थमेव तत्र प्राणः एव ज्येष्ठः इति उच्यते। अतः वयसः आधिक्येन ज्येष्ठत्वं तथा श्रेष्ठत्वं कथं भवति? गुणस्य आधिक्येन श्रेष्ठत्वं भवति। श्रेष्ठत्वम् इति एका आख्यायिका वर्तते। वयसज्येष्ठत्वं तु सुस्पष्टमेव, यदा जीवनस्पन्दितं न भवति तदानीं तत्र प्राणसञ्चारः न प्राणसञ्चारः एव, यदा स्पन्दितं भवति तदा प्राणसञ्चारः भवति इति वयं वदामः। अतः प्राणसञ्चारः प्राणस्य प्रवेशेन एव भवति, प्राणस्य आगमनेन एव, यत् स्पन्दनरूपं तदेव स एव प्राणः इति। पुनः अत्र गुणस्य आधिक्येन कथम् अस्माकम् अन्येभ्यः इन्द्रियेभ्यः प्राणः गुणेन अधिकः? हा, तत्र आख्यायिका वर्तते, एकदा सर्वाणि इन्द्रियाणि परस्परेषु विवदमानानि सञ्जातानि, तेषां विवादसमाधानाय ते प्रजापतेः सम्मुखं गतवन्तः। त प्रजापति उक्तवान् शरीरं त्यक्त्वा यस्य इन्द्रियस्य गमनेन शरीरं निश्चलं भवति निष्क्रियं भवति तदेव इन्द्रियं सर्वश्रेष्ठमिति। अनेन सर्वादौ एव वाक् इन्द्रियं शरीरात् निर्गतं। वाक्न्द्रियस्य निर्गमनेन मनुष्यः जीवति संसारे। वाग्न्द्रियस्य एकस्य इन्द्रियस्य एव परीक्षा सञ्जाता। वाग्न्द्रियं सर्वादौ एव अपगतं शरीरात्, तदनन्तरम् अपि शरीरं जीवनधारणं करोति, यतोहि मुखाः जीवनधारणं करोति, येषां वाक्शक्तिर्नास्ति तेऽपि तु जीवनधारणं कुर्वन्ति संसारे। अतः तत्र न किञ्चित् पार्थक्यं सञ्जातं यदि वाग्न्द्रियं शरीरात् अपगतं भवेत्। ततः पुनः वाग्न्द्रियः पराजितः इति मत्वा पुनः शरीरे प्रविष्टवत् इन्द्रियम् इति प्रविष्टवत्। तदनन्तरं पुनः चक्षुरिन्द्रियम् अपगतं शरीरात्, चक्षुरिन्द्रियस्य अपगतेन अपि शरीरं जीवितं तिष्ठति, यतोहि अन्धाः अपि जनाः संसारे निवसन्ति। पुनः तत्र श्रवणेन्द्रियम् अपगतं शरीरात्, श्रवणेन्द्रियस्य अपगतेन अपि शरीरं जीवितं भवति, यतोहि तत्र बधिराः अपि संसारे जीवन्ति। पुनः तत्र उच्यते मनः अपि शरीरात् अपगतं, मनः अपि आन्तरिक इन्द्रियं, तथापि मनः अपगतं, मनसः अपगतेन अपि शरीरं जीवनधारणं करोति, यतोहि तत्र उन्मत्ताः नाम उन्मत्त कहिले पागल, पागलमानङ୍କର ମନ ଅଛି ବୋଲି କିଛି ଅଛି? କିମ୍ବା ଶିଶୁମାନେ, ଶିଶୁମାନଙ୍କର ବି ମନ ନାହିଁ କି ପାଗଳମାନଙ୍କର କିଛି ମନ ନାହିଁ? ତ ତେ ବି ସଂସାରେ ଜୀବନ୍ତି, ଜୀବନ ଧାରଣାୟ ଏତସ୍ୟ ଇନ୍ଦ୍ରିୟସ୍ୟ ନ ତଥୈବ ମହତ୍ତ୍ୱମ୍ ଇତି ତତ୍ ପ୍ରତିପାଦିତମ୍ ସଞ୍ଜାତମ୍। ଏକେ ଏବଂ ରୂପେଣ ଯବା ଇନ୍ଦ୍ରିୟାଣି ତଥା ଅପଗତାନି ଅନନ୍ତରମ୍ ସର୍ବେଷାମ୍ ଇନ୍ଦ୍ରିୟାଣାମ୍ ଅନନ୍ତରମ୍ ଯଦା ପ୍ରାଣେନ୍ଦ୍ରିୟମ୍ ଅପଗତମ୍ ଶରୀରା ତଦାନୀ शरीरं मृतवत् जडवत् एव निपतितं जातं, तथा अन्यानि इन्द्रियाणि अपि तत्र किं निष्क्रियाणि सञ्जातानि। अ
अन्यानि इन्द्रियाणि अपि निष्क्रियाणि सञ्जात प्राणस्य अपगतेन अन्यानि इन्द्रियाणि यदा निष्क्रियाणि सञ्जातानि तदनन्तरं सर्वे सर्वाणि इन्द्रियाणि अवबुद्धानि यत् प्राणः एव श्रेष्ठः इति यतोहि प्राणस्य अवस्थानेन एव अस्माकम् अवस्थानं प्राणस्य अपगतेन एव अस्माकम् अपि निष्क्रियत्वं जडत्वम् इति अतः प्राणः श्रेष्ठः एवं रूपेण एका रोचिका रुचिका आख्यायिका तत्र वर्तते तत्र प्रथमाध्याये एव वर्तते पुनः द्वितीयाध्यायस्य विषयः द्वितीयाध्याये किं किं वर्णितमस्ति द्वितीयाध्याये द्वितीयाध्याये षड् ब्राह्मणानि सन्ति द्वितीयाध्याये षड् ब्राह्मणानि सन्ति तत्र अभिमानिनः तत्र संवादः अत्र वर्तते अभिमानिनः गार्गस्य तथा शान्तस्वभावस्य काशीनरेशस्य अजातशत्रोः संवादः अत्र वर्णितः अस्ति अभिमानिनः गर्वभावः यस्य मनसि वर्तते गर्वभावः इति तत्र तु भिन्नः कथा तत्तु औद्धत्यम् इति गर्वस्य अपरं नाम परन्तु अभिमान भिन्नं भवति अभिमानिनः गार्ग्यस्य तथा शान्तस्वभावस्य तथा शान्तस्वभावस्य काशीनरेशस्य अजातशत्रोः सम्बन्धः वर्णितः अस्ति अजातशत्रोः सम्बन्धः वर्णितः अस्ति पुनः अस्य अत्र अस्मिन्नेव द्वितीय अध्याये याज्ञवल्क्यः साक्षात् याज्ञवल्क्यस्य कथा साक्षात् एव आगच्छति तत्र याज्ञवल्क्यः द्वितीयाध्याये उक्तमस्ति यथा याज्ञवल्क्यस्य पत्नी द्वयम् आसीत् याज्ञवल्क्यस्य पत्नी द्वय कोऽपि जानाति तयोः नाम किं याज्ञवल्क्यस्य पत्नीद्वयम् आसीत् कात्यायनी मैत्रेयी च कात्यायनी मैत्रेयी च वानप्रस्थसमयः यदा समागतः आचार्यस्य सः यदा गृहत्यागं कृत्वा गृहत्यागं नाम सांसारिकजीवनं त्यक्त्वा यदा सः केवलं साधनायां स्थास्यति इति मत्वा गृहात् एव वनं प्रति गतवान् तदानीमेव सः तस्य पत्नीद्वयस्य मध्ये स्वस्य या सम्पत्तिः आसीत् तत् आवण्टनं करोति परन्तु तत्र मैत्रेयी ज्ञानसम्पन्ना भवति बुद्धिमती भवति सा पृष्टवती किं भो अनेन अनया सम्पत्त्या मया तदेव आनन्दम् अवाप्स्यते येन संसारे न किञ्चित् आवश्यकम् अन्यत् किञ्चित् न आवश्यकम् अनेन याज्ञवल्क्यः प्रत्युत्तरितवान् सम्पद्भिः न कोऽपि तथैव ब्रह्मज्ञानम् आत्मज्ञानं वा सम्प्राप्नोति सम्पद्भिः मनुष्यः तथैव सुखी भवति यथा सर्वे सांसारिकमनुष्याः एव सुखिनः भवन्ति तर्हि तत्र मैत्री उक्तवती तर्हि अनेन सम्पदा मया किम् आवश्यकम् अस्य सम्पदः किं वा तात्पर्यं मत्कृते मह्यं तु ब्रह्मज्ञानम् आवश्यकम् परन्तु कात्यायनी तत्र भौतिकसम्पत्त्या एव सन्तुष्टा सञ्जाता परन्तु मैत्रेयी तथा न सन्तुष्टा सञ्जाता
तदनन्तरमेव याज्ञवल्क्यः मैत्रेयीं प्रति ब्रह्मज्ञानोपदेशं करोति, आत्मज्ञानोपदेशं करोति। तत्र प्रसिद्धं वाक्यं भवति, आत्मा वा अरे द्रष्टव्यः, आत्मा वा अरे द्रष्टव्य, अतीव प्रिया आसीत् तत्र याज्ञवल्क्यस्य। अतः अरे अरे इति सम्बोधनं, आत्मा वा अरे एकत्र एव वर्तते, वा अरे आत्मा वा अरे द्रष्टव्यः, अरे द्रष्टव्यः, श्रोतव्यः, निदिध्याशितव्यः, निदिध्याशी भाषितव्यः, मैत्रेयी सम्बोधनेन एव उक्तवान् अस्ति, मैत्रेयी इति। आत्मा वा अरे द्रष्टव्यः, श्रोतव्यः, निदिध्याशितव्यः, मैत्रेयी। श्रोतद्रष्टव्यः तत्र ज्ञानचक्षुषा एव द्रष्टव्यः, श्रोतव्यः तद्विषयकं ज्ञानं, गुरोः उपदेशं उपदेशः श्रोतव्यः, निदिध्याशितव्यः मननयोग्यः इति। तत्र आत्मा वा अरे द्रष्टव्यः, श्रोतव्यः, निदिध्याशितव्यो मैत्रेयी इति तत्र द्वितीयाध्याये एव वर्तते। द्वितीयाध्याये चतुर्थब्राह्मणे वर्तते, द्वितीयाध्याये चतुर्थब्राह्मणे, द्वितीयाध्याये चतुर्थ ब्राह्मणे, चतुर्थ ब्राह्मणे, द्वितीयाध्याये चतुर्थ ब्राह्मणे एव वर्तते। तत्र पुनः तृतीय अध्याये किं वर्तते, तत्र तृतीय, हा अपरः एकः प्रसङ्गः अत्र वर्तते। यदा आत्मज्ञानस्य उपदेशं करोति आचार्यः याज्ञवल्क्यस्य स्वस्य पत्नीं मैत्रेयीं प्रति, तदा सः एकं रोचकं वर्णनं कृतवान् अस्ति। किं तत्र रोचकं वर्णनं, तत्र सः वर्णयति, मम पुत्रः मत्कृते प्रियः भवति, मम पत्नी मत्कृते प्रिया भवति, किमर्थं भवति, हा तत्र तत्र शोभनं वाक्यं तत्र वर्तते, हा कण किम् आत्मनः कृते एव सर्वं प्रियं भवति, मत्कृते नाम नामरूपधारी अस्य शरीरस्य कृते, हा पुत्रः प्रियः न भवति, अपि तु अस्मिन् नामरूपात्मके शरीरे यः आत्मा वर्तते तस्य आत्मनः कृते एव पुत्रः प्रियः भवति। एवं रूपेण नामरूपधारिणः शरीरधारिणः मनुष्यस्य कृते तस्य पत्नी प्रिया न भवति, अपि तु तत्र नामरूपात्मके शरीरे यः आत्मा वर्तते तस्य आत्मनः कृते एव पत्नी प्रिया भवति, आत्मनः कृते एवं सर्वं प्रियं भवति। आचार्यः माता पुत्र पत्नी यः यः सम्बन्धः अस्मिन् संसारे वर्तते, यदि कः कश्चित् सम्बन्धः अस्माकं कृते प्रियतरः प्रियकरः भवति तर्हि आत्मनः कृते एव भवति, न तु अन्यस्य कस्यापि वस्तुनः कृते किञ्चिदपि न प्रियं भवति, प्रियः भवति, प्रिया वा भवति इति महान् तथ्यः, महत् तथ्यं तत्र प्रदत्तम् अस्ति। एतत्तु माने कौणसि कथा आमको भल् लगुचि, भल् लगुचि माने मो आत्माको आत्मा सेठि दायी, हा ए शरीर मन बा देह ए ए कथा बाह्यरो नाम मोर एई नामधारी एई मनुष्यटा एमिति शरीरधारी एथिपाई किए कहार प्रिय हे नथाय, आत्मा पाइकरी कहार प्रिय होइथाय, एटा गोटे बहुत बड़ तथ्य एठी बृहदारण्यक उपनिषदरे दिया जाइछि। तापरे कहीं ना ये आत्माटे से आत्मा को जाणी चिन्हीचे, तो से दृष्टि माने आत्मा तो सब एक ए आत्मार एकात्मता अच्छी, किंतु गोटे गोटे मत कहीं भल लगे तो आत्मार किसी संबंध पूर्वर थी से भल लगे, यही सब जिनस जो अच्छी से गोटे बहुत बड़ तथ्य यही उपनिषद। तापर तृतीय एवं चतुर्थ अध्याय को जीवा, हाँ तृतीय चतुर्थ अध्याय जनक, राजा जनक तुमको कही जनक, हाँ जनक पदम एक उपाधि विशेष न तो सीतायाः पिता जनक, सीतायाः पितायाः उपाधि जनक आसीत्, परंतु एवं न
यत स एव एक एव जनकः अन्यथा तु अत्र बृहदारण्यकोपनिषदि यः जनकः वर्णितः अस्ति तस्य प्रमाणं वयं कथं दातुं शक्नुमः जनकः इति तत्र अन्यत्रापि एवं व्यासशब्दः जनकशब्दः इति एते कतिपय शब्दाः सन्ति ये शब्दाः उपाधिविशेषाः न तु एकस्य व्यक्तेः एकस्य व्यक्तिविशेषस्य नाम इति तदनन्तरम् अत्र तृतीय अध्याये जनकस्य राजसभायां बहुभिः ब्रह्मवादिभिः आचार्यस्य याज्ञवल्क्यस्य संवादः प्रचलति शास्त्रार्थः प्रचलति तथा सर्वे याज्ञवल्क्यात् पराजिताः अपि भवन्ति अतः याज्ञवल्क्यस्य तत्त्वज्ञानस्य गंभीरता महत्ता अत्र अत्र परिदृश्यते तृतीयाध्याये अस्मिन् प्रसङ्गे मया अपरः अपि तत्र किं कथा अहम् अपरां कथामेव श्रावयामि तृतीयाध्याये राज्ञः जनकस्य राजसभायां बहुभिः ब्रह्मवादिभिः बहुभिः ब्रह्मवादिभिः शास्त्रार्थेन याज्ञवल्क्यः सर्वश्रेष्ठः इति प्रमाणितः भवति शास्त्रार्थेन पराजयति किन्तु इति आउ गोटे कथा अच्छे पिल्ले तुमको मुँ कहिबी तत्र राजा जनकः कदाचित् तटस्थः श्रोता भवति कदाचित् सः अपि शास्त्रार्थं करोति तत्र राजा जनकः तटस्थनाम न भागग्रहणं करोति केवलं दर्शकः एव भवति तत्र राजा जनकः तटस्थः श्रोता भवति कदाचित् शास्त्रार्थमपि करोति अत्र गार्गी इति बचक्नवी गार्गी बाचक्नवी गार्गी कदाचित् अत्र राजसभायाम् आगत्य याज्ञवल्क्येन सह शास्त्रार्थं करोति पश्यतु तदानीं नारीणां का स्थितिः आसीत् तत्र भवन्तः द्रष्टुं शक्नुवन्ति गार्गी इति ब्रह्मवादिनी आसीत् गार्गी बचक्नो ऋषेः कन्या गार्गी याज्ञवल्क्येन सह आत्मज्ञानं ब्रह्मज्ञानम् आश्रित्य एव शास्त्रार्थं करोति तत्र शास्त्रार्थः सम्पूर्णतया अत्र लिखितमस्ति बृहदारण्यक कः प्रश्नः तया पृष्टः आचार्येण याज्ञवल्क्येन किं उत्तरं प्रदत्तं तत्र सर्वं लिखितमस्ति तत्र सः परन्तु तस्याः अन्तिमप्रश्नस्य उत्तरं दातुं याज्ञवल्क्यः असमर्थः सञ्जातः अनेन सह यद्यपि वयं प्रार्थनां कुर्मः याज्ञवल्क्यः किम् अक्रोधः इति क्रोधस्य जयं कृतवान् आसीत् इति परन्तु अत्र पुनः अस्ति सः किञ्चित् क्रुद्धः सञ्जातः अस्ति तथा गार्गिं प्रति उत्तरं ददाति यदि भवति एवम् अतिप्रश्नं मा कार्षिः गार्गी हले अतिप्रश्नं मा कुरु इति अर्थः अतिप्रश्नं मा कार्षिः हा तत् त्वदीयं शिरः स्कन्दच्यूतं भवेत्
ଯଦି ତୁମେ ବହୁତ ପ୍ରଶ୍ନ ପଚାରି ଅତି ପ୍ରଶ୍ନ ପଚାରିବ, ଏହା ପ୍ରଶ୍ନକୁ ଅତିକ୍ରମ କରିଗଲା। ଅତି ପ୍ରଶ୍ନ କହୁଛନ୍ତି ସେ, ଅତି ପ୍ରଶ୍ନ ଯଦି ପଚାରିବ ତୁମର ମସ୍ତକ ଶରୀରରୁ ଭିନ୍ନ ଭିନ୍ନ ହେଇଯିବ ବା ସ୍କନ୍ଧରୁ ଅଲଗା ହେଇଯିବ, ଏ କଥା ଏମିତି ବି କହିଛନ୍ତି ଗୋଟେ ଲାଇନ। ତା ମାନେ କ'ଣ, ସେଠି ସେ ପରାସ୍ତ ହେଲେ, ଉତ୍ତର ଦେଇପାରୁନାହାନ୍ତି। ସେ ପ୍ରଶ୍ନ ପଚାରୁଛନ୍ତି, ପ୍ରଶ୍ନର କିଛି ଏମିତି କିଛି ପ୍ରଶ୍ନ ଅଛି ଯେ ତାର ଉତ୍ତର ନାହିଁ। ଏ କଥା ଯାହା ବି ହଉ, ବ୍ରହ୍ମଙ୍କ ବିଷୟରେ ଯେଉଁ ଅନ୍ତିମ ସୋପାନର ପ୍ରଶ୍ନକୁ ଗାର୍ଗୀ ପଚାରିଛନ୍ତି ଏବଂ ସେ ତାର ଉତ୍ତର କହିନାହାନ୍ତି ଏବଂ ଅତି ପ୍ରଶ୍ନ ପଚାରନି ବୋଲି ତାଙ୍କୁ ରୋକି ଦେଇଛନ୍ତି। ତ ଗାର୍ଗୀଙ୍କର ଯେଉଁ ମହତ୍ତା ଏଥିରେ ଅଛି, ବଚକନ କନ୍ୟାଙ୍କ ଗାର୍ଗୀଙ୍କର ଯେଉଁ ମହତ୍ତା ଏଠି ପ୍ରତିପାଦିତ ହେଇଛି, ସେ ବ୍ରହ୍ମବାଦିନୀ ଥିଲେ ବୋଲି ମଧ୍ୟ କୁହାଯାଇଛି। ତାପରେ ଚତୁର୍ଥ ଅଧ୍ୟାୟରେ କ'ଣ ବିଷୟବସ୍ତୁ ରହିଛି, ଯେ ଚତୁର୍ଥ ଅଧ୍ୟାୟରେ ତତ୍ତ୍ୱଜ୍ଞାନସ୍ୟ ପରିଚର୍ଚ୍ଚା ଏବ ବର୍ତ୍ତତେ। ଚତୁର୍ଥ ଅଧ୍ୟାୟ ତତ୍ତ୍ୱଜ୍ଞାନସ୍ୟ ପରିଚର୍ଚ୍ଚା। ତତ୍ତ୍ୱଜ୍ଞାନସ୍ୟ ପରିଚର୍ଚ୍ଚା ଚତୁର୍ଥ ଅଧ୍ୟାୟରେ ତତ୍ତ୍ୱଜ୍ଞାନର ପରିଚର୍ଚ୍ଚା ହେଇଛି। ପଞ୍ଚମ ଅଧ୍ୟାୟର ବିଷୟବସ୍ତୁ କାତ୍ୟାୟନୀ ଏବଂ ମୈତ୍ରୀଙ୍କ ସମ୍ବାଦ। କାତ୍ୟାୟନୀ ମୈତ୍ରୀ ଯଜ୍ଞବଳିକାଙ୍କର ଦୁଇଜଣ ପତ୍ନୀ, ତାଙ୍କର ସମ୍ବାଦ। ହଁ, ପଞ୍ଚମ ଅଧ୍ୟାୟ କାତ୍ୟାୟନୀ ମୈତ୍ରୀୟୋ ସମ୍ବାଦ ପୁନଃ ପୁନରେକବାରଂ ବର୍ଣ୍ଣିତମସ୍ତି। ପଞ୍ଚମ ଅଧ୍ୟାୟ କାତ୍ୟାୟନୀ ମୈତ୍ରୀୟୋ କାତ୍ୟାୟନୀ मैत्रेयोः इति द्वितीया, मैत्रेयोः संवादः पुनरेकवारं वर्णितमस्ति। तत्र पुनः पञ्चमाध्याय नीतिविषयकं, सृष्टिविषयकं, परलोकविषयकं तथ्यं परिवर्णितमस्ति। अपि च नीतिविषयकं सृष्टिसंबंधितं परलोकविषयकं वर्णनम् अवाप्यते। वर्णनम् अवाप्यते इति तत्र लिखतु, वर्णनम् अवाप्यते। ततः षष्ठाध्याये, अन्तिमाध्याये किं तत्र वर्तते, प्रवहणजैवलेः, प्रवहणजैवली इति अपरः एकः नामः, श्वेतकेतोः आरुणेयस्य दार्शनिकः संवादः परिवर्णितः अस्ति। यत्र जैवलीः पञ्चाग्निविद्यायाः विवेचनं करोति, यस्याः पञ्चाग्निविद्यायाः परिचर्चा कठोपनिषदि अपि अवाप्यते, यमुनचिकेतसंवादे अपि दृश्यते। षष्ठाध्याये षष्ठाध्याये प्रवहणजैवलेः तथा आरुणेय श्वेतकेतोः आरुणेयस्य श्वेतकेतोः श्वेतकेतु यः तत्र षष्ठाध्याये वर्णितः अस्ति, छान्दोग्य उपनिषदि श्वेतकेतु, तत्र प्रवहणजैवलेः तथा श्वेतकेतोः आरुणेयस्य सत्यकाम जाबालेः पुत्रः प्रवहणः, तत्र अरुणऋषेः पुत्रस्य आरुणेयः श्वेतकेतु इति, आरुणेयस्य श्वेतकेतोः आरुणेयस्य श्वेतकेतोः श्वेतकेतोः संवादः दृश्यते। श्वेतकेतोः संवादः दृश्यते अत्र।
तत्र तत्र याज्ञवल्क्यस्य तत्त्वज्ञानम् अतीव प्रामाणिकं तर्कपूर्णं च उपनिषद् युगे इति याज्ञवल्क्यः सर्वमान्यः तत्त्वज्ञः विद्वान् ब्रह्मवेत्ता इति अत्र न कोऽपि तत्र अस्वीकारं करोति तत्र एवमेव अन्तिमवाक्यं अस्माभिः तत् लेखनीयं याज्ञवल्क्यस्य तत्त्वज्ञानं याज्ञवल्क्यस्य तत्त्वज्ञानं सर्वमान्यम् आसीत् उपनिषद् युगे एषः सर्वमान्यः ब्रह्मवेत्ता सर्वमान्यः तत्त्वज्ञः ब्रह्मवेत्ता विद्वान् इति वक्तुं शक्यते अस्तु इदानीं तत्र अस्माकं यः श्लोकः आसीत् मुक्तिक उपनिषदि ईशकेन कठप्रश्न मुण्ड मण्डुक्यतित्तिरि ऐतरेयं च छान्दोग्यं बृहदारण्यकं दश इति यः श्लोकः आसीत् तस्य श्लोकस्य आधारेण अस्माभिः क्रमशः दश उपनिषदः अपरिचर्चिताः तत्र कति अध्यायाः सन्ति किं किं तत्र मुख्यप्रतिपाद्यः विषयः वर्तते तत्र अध्यायदृष्ट्या के विषयाः सन्ति एतत् सर्वम् अस्माभिः परिचितम् अस्याम् उपनिषदि अपि अपरः एकः प्रसङ्गः वर्तते अस्याः बृहदारण्यक उपनिषदः अन्ते तत्र ऋषीणाम् एका वंशावली वर्णिता अस्ति ध्यानेन शृण्वन्तु ऋषीणां वंशावली अस्याः उपनिषदः अन्ते वर्णितमस्ति इति लिखतु ऋषीणां वंशावली अस्याः उपनिषदः अन्ते उपरि एव लिखिष्यन्ति उपनिषदः अन्तिमब्राह्मणे वर्णिता अस्ति अन्तिमब्राह्मणे वर्णिता परन्तु तत्र किं वैशिष्ट्यं जानन्ति छात्राः तत्र अस्माकं यः गोत्रविशेषः भवति पितुः पितामहस्य प्रपितामहस्य वा कस्यापि पितृपुरुषाणां तत्र पितृपुरुषस्य वा ऋषेः नामानुसारम् अस्माकं पूर्व वंशजाः ये ऋषयः आसन् तेषां नामानुसारम् एव अस्माकं गोत्रः सञ्जातः अस्ति परन्तु अत्र पश्यन्ति जानन्ति छात्राः तत्र ऋषीणां नाम्नः प्राक् मातॄणां नामानि लिखितानि सन्ति एका दीर्घा तत्र सूची वर्तते मया तु कौतूहलेन तत् पठितं तत्र किमर्थम् एवं लिखितमस्ति यतोहि सर्वत्र एव तत्र पितृप्राधान्यसमाजः अस्माकम् इति वयं वदामः तत् वैदिकसमाजः वस्तुतः परन्तु अत्र मातृप्राधान्यं कथम् आसीत् पश्यन्तु भवन्तः अहं कतिपयानि वाक्यानि पठामि शृण्वन्तु पश्यन्तु तत्र कतिपयानि वाक्यानि अत्र शृण्वन्तु मातॄणां नामानि तत्र लिखितानि सन्ति कथं लिखितानि सन्ति तस्य कारणमपि आचार्येण शङ्करेण तत्र प्रदत्तमस्ति कथं मातृनामानि अत्र दृश्यन्ते यतोहि सम्पूर्णस्य उपनिषत् साहित्यस्य भाष्यम् आचार्येण शङ्करेण देख पश्यतु पौतिमासपुत्रः कात्यायनीपुत्रात् तत्र
किं तत्र असेंडिंग ऑर्डर इति क्रमेण एव लिखितमस्ति. पौतिमासि पुत्रः पौतिमासि मातुः नाम, कात्यायनी मातुः नाम, पौतिमासि पुत्रः कात्यायनी पुत्रात्, कात्यायनी पुत्रः गौतमी पुत्रात्, गौतमी पुत्रः भारद्वाजी पुत्रात्. तत्र ऋषेः परंपरा, तत्र शास्त्रपरंपरा वर्णिता अस्ति. गौतमी पुत्रः भारद्वाजी पुत्रात्, भारद्वाजी पुत्रः पाराशरी पुत्रात्, पाराशरी पुत्रः औपस्वस्तिपुत्रात्, औपस्वस्तिपुत्रः पाराशरीपुत्रात्, पाराशरीपुत्रः कात्यायनीपुत्रात्, एवं रूपेण कात्यायनीपुत्रः कौशिकीपुत्रात्, कौशिकीपुत्रः आलम्बीपुत्रात्, एवं रूपेण तत्र एका सुदीर्घ ऋषिपरम्परा अत्र उल्लिखिता वर्तते. अत्र कारणं किं लिखितमस्ति भवन्तः जानन्ति वा? कारणम् आचार्येण शङ्करेण लिखितमस्ति अत्र. कथम्? अनेन समस्त प्रवचनवंश अयं न मन्त्र मत्र किम् अत्र कारण अत्र यः या वंशपरम्परा उल्लिखिता अस्ति तत्र वंशपरम्परा नाम अत्र शास्त्रपरम्परा. शास्त्र अस्मात् ऋषेः अयं ऋषिः शास्त्रं पठितवान्, अस्मात् ऋषेः अयं ऋषिः शास्त्रं पठितवान्, एवं रूपेण न तु अस्य पुत्रः एषः, अस्य पुत्रः एषः, एवं रूपेण न. परन्तु गुरुशिष्यपरम्परा अत्र वंशपरम्परा इति, तत्र विद्यावंशपरम्परा उल्लिखिता अस्ति, न तु कुलवंशपरम्परा वा जन्मवंशपरम्परा अत्र न उल्लिखिता अस्ति. अत्र विद्यावंशपरम्परा उल्लिखिता वर्तते. अत्र पुनः तत्र मातुः प्राधान्येन एव उल्लिखिता वर्तते. कारणम् आचार्यशङ्करेण लिखितमस्ति तत्र तत्र अत्र स्त्रीविशेषणेन एव पुत्रविशेषणात् आचार्यपरम्परा उल्लिखिता वर्तते. कथं न तत्र मातुः तत्र लिखितमस्ति मातुः गुणेन एव पुत्रः स्त्रीप्राधान्यात् गुणवान् पुत्रो भवति इति. हलो, स्त्रीप्राधान्यात् गुणवान् पुत्रः भवति. यदि मातुः प्राधान्यं भवति कस्यापि सन्तानस्य उपरि तर्हि सः सन्तानः मातुः सद्गुणेन एव गुणसम्पन्नः भवति इति अत्र कारणम् आचार्येण शङ्करेण लिखितमस्ति. पश्यतु कुत्र तत्र मातृजातेः वा अथवा स्त्रीसमाजस्य आदरः नासीत् कुत्र वा वैदिकसमाजे? पश्यतु भवन्तः, अत्र प्रमाणमस्ति. यज्ञवल्क्यः सर्वमन्य ऋषिः तस्य एव ऋषेः उपनिषदि अत्र मातृवंश नामेन मातुः नाम उल्लेखेन एव तत्र ऋषिपरम्परा उक्ता वर्तते. तर्हि तन्नतन्नरूपेण पठन्तु तत्र सूक्ष्मेच्छितया एव पठन्तु. पठनेन एव सर्वं किं तत्र लिखितमस्ति. अन्धविश्वासेन विश्वासं न कुर्वन्तु यत् नारीणां कुत्रापि तत्र अनादरः आसीत्, तत्र एवम् आसीत्, तत्र तथा एवम् आसीत् इति यत् यत् तत्र किम् अत्र कानकुहा कथा ये कहिला त हाँ जेटा हेथिव अरे बाब तुम्हें निजे पढ़ी ना देख से कौन लिखाई केते बड़ा गोटे उपनिषद एटा जहाँकि प्रकृत कथा कहले ब्राह्मण भाग ए ब्राह्मण भाग रे देख से तो से ब्राह्मण रे ही अच्छी आरण्यक भी अच्छी एटे उपनिषद भाव उपस्थापित होती एटी शहे पर ऋषि मानकर जो विद्यावंश परंपरा लिखा भी होती जेटा मानने जन्मवंश परंपरा नुहे ये विद्यावंश परंपरा मानने प्रवचन परंपरा प्रवचन कहार अर्थ हो पाए किए शिष्य भाव में पुओ भी रही पार कि असुविधा नहीं किंतु जो प्रवचन परंपरा कहले शास्त्रटा को प्रवचन कराइबा मैंने अध्यापन परंपरा जो पुत्र बापा ना लिखाही माँ ना लिखाई ये जो गुरुत्वपूर्ण कथा से कारण शंकर दौंती माँ गुण प्राधान्य पुत्र गुण पुत्र गुण संपन्न हुए यहाँ ये कारण भाव में लिखाई. चलो आग को जीपे आमर एटी सरला आत्मा अरे द्रष्टव्यः एटी अरेटा को हाँ संधि कराही पिले मुझे तुमको लिखिली ना से आत्मा बा अलग लिखाई पुणी तापर अरे अलग लिखाई हाँ सेठी संधि करा जाए. आ गोटे उपनिषद गुरुत्वपूर्ण जहाँ उपरे आचार्य शंकर भाष्य मिले हाँ अपरा एका उपनिषद वर्तते जस्योपरि यस्याः उपरि आचार्यस्य शंकरस्य भाष्यम् उपलभ्यते. श्वेताश्वतरोपनिषद् तेन वेदेन सह संबंधिता श्वेताश्वतर उपनिषद कृष्ण यजुर्वेदेन सह संबंधितम् कृष्ण यजुर्वेदेन सह एषा उपनिषद् वस्तुतः शैव दर्शनस्य प्रारंभः अस्या उपनिषदि
सञ्जातः शैवदर्शनस्य साङ्ख्ययोगस्य प्राधान्यं साङ्ख्ययोगदर्शनस्य प्राधान्यं योगदर्शनस्य प्रारम्भः अपि अस्याम् उपनिषदि इति वयं वक्तुं शक्नुमः। यद्यपि योगो विषये किञ्चित् कठोपनिषदि अपि किञ्चित् वर्णनं कठोपनिषदि अपि अवाप्यते, तथापि सुस्पष्टतया योगदर्शनस्य प्रारम्भः श्वेताक्षर उपनिषदि सञ्जातः अस्ति इति। अत्र अस्याम् उपनिषदि तत्र अध्यायत्रयं वर्तते, अस्याम् उपनिषदि अध्यायत्रयं वर्तते, त्रयः अध्यायाः सन्ति, वाक्यं पूर्णं करिष्यन्ति, अध्यायाः सन्ति। तत्र प्रथमाध्याये अत्र तत्र प्रथमाध्याये किम् उपनिषदः यः विषयः प्रथमाध्याये सूर्यस्य सवितृदेवस्य महत्त्वं तत्र वर्णितमस्ति। सवितुः देवस्य महत्त्वं वर्णितमस्ति। द्वितीयाध्याये वस्तुतः योगतत्त्वस्य वर्णनं वर्तते। द्वितीयाध्याये योगतत्त्वस्य विशदवर्णनम् अवाप्यते योगतत्त्वस्य विशदवर्णनम् अवाप्यते। न तु केवलं तृतीयाध्याये, अधिकाः अध्यायाः अपि सन्ति। तृतीयाध्यायात् पञ्चमाध्यायपर्यन्तं पञ्चमाध्यायपर्यन्तं शैवदर्शनस्य साङ्ख्यसिद्धान्तानां वर्णनम् अवाप्यते। शैवदर्शनस्य साङ्ख्यतत्त्वानां च वर्णनम् अवाप्यते। शैवदर्शनस्य साङ्ख्यतत्त्वसिद्धान्तानाम् अन्तिमाध्याये नाम षडध्यायाः सन्ति। अन्तिमाध्याये अत्र गुरुभक्तेः गुरुतत्त्वस्य महत्त्वं वर्णितमस्ति। अन्तिमे षष्ठाध्याये गुरुभक्तेः गुरुः द्विविधः छात्रः, गुरुभक्तेः गुरुतत्त्वस्य च वर्णनम् अवाप्यते। तत्र एकः शिक्षागुरुः, एकः दीक्षागुरुः, वयं तु यथा यदि प्राचीनपरम्परायाः दृष्ट्या वदिष्यामः तर्हि वयं सर्वे शिक्षागुरवः, ये पाठयन्ति पारम्परिकशिक्षापद्धत्या एव पाठयन्ति, ते शिक्षागुरवः। परन्तु ये तु अध्यात्मगुरवः भवन्ति ते दीक्षागुरवः इति, अध्यात्मदिशि ये प्रवर्तयन्ति स्वस्य अनुजायिनं ते भवन्ति एव दीक्षागुरवः। तर्हि मनुष्यजीवने शिक्षागुरुः तथा दीक्षागुरुः इति उभयस्य प्राधान्यं वर्तते। अत्र गुरुभक्तिः देशभक्तिवत् इति अत्र वर्णिता अस्ति। यस्य देवे परा भक्तिर्यथा देव तथा गुरु, यस्य देवे इति प्रसिद्धं वाक्यम् अत्र वर्तते। यस्य देवे परा भक्तिः, देवतायां यथा भक्तिः तथा गुरोरपि कर्तव्या इति देवभक्तिः, सारि दे क्षम्यतां, यथा गुरुभक्तिः तथा देवभक्तिः इति कार्या इति उक्तमस्ति। यथा देवे परा भक्तिः
पराभक्ति तथा यथा देवे जस्य देवे पराभक्ति जस्य देवे पराभक्ति यथा देवे तथा गुरु इति वाक्यं श्वेताशतरुपनिषदः षष्ठाध्याये वर्णितमस्ति। षष्ठाध्यायस्य त्रयोविंशतमे श्लोके वर्णितमस्ति। तस्य तर्हि तत्र साङ्ख्यदर्शनस्य तत्र प्रकृतिपुरुषयोः प्राधान्यं यस्मिन् दर्शने वर्तते इति साङ्ख्यदर्शनं षडत् आस्तिकदर्शनेषु प्रथमं दर्शनं भवति खलु। साङ्ख्यदर्शनेन सह योगदर्शनस्य सम्बन्धः वर्तते। तत्र साङ्ख्ययोगयोः विशद्वर्णनं यत्र भगवद्गीतायाम् अपि साङ्ख्ययोगस्य प्राधान्यमस्ति, तत्र भागवतपुराणे अपि साङ्ख्ययोगयोः तत्त्वानि सन्ति। अत्र साङ्ख्ययोगदर्शन दर्शनद्वयोः अत्र अजामेकां लोहितशुक्लकृष्णाम् इति प्रसिद्धं वाक्यं नेट् परीक्षायाम् अपि बहुवारं इदं वाक्यम् आगच्छति। अजामेकां लोहि किं तस्य नाम अजामेकां लोहितशुक्लकृष्णां, तत्र लोहितवर्णः नाम रक्तवर्णः, शुक्लवर्णः नाम श्वेतवर्णः, कृष्णवर्णः इति वर्णत्रयं तत्र गुणत्रयाणां सत्त्वरजतमगुणानाम् एव एते वर्णाः प्रकाशकाः भवन्ति इति साङ्केतिकरूपेण। तत्र अजाम् एकां लोहितशुक्लकृष्णाम् इति वाक्यं गुणत्रयस्य साम्यावस्थायाम् अवस्थितायाः प्रकृतेः संकेतं करोति। गुणत्रयेषु साम्यावस्थापन्ना प्रकृतेः, प्रकृति को एठे अजा बोली कह पिले प्रकृतेः अजायाः संकेतं करोति। तदनन्तरम् अत्र पुनः क्षरब्रह्म अक्षरब्रह्म इति, क्षरब्रह्म नाम जीवात्मा, अक्षरब्रह्म इति परमात्मा इति एतयोः अपि वर्णनम् अस्मिन् अत्र प्राप्यते। अत्र नै भगवद्गीतायामपि वर्तते अक्षरब्रह्मणः तत्र जीवः अयं जीवात्मा अक्षरक्षरयोः समावेशः। जीवात्मा परमात्मनोः वर्णनम् अत्र क्षरब्रह्म अक्षरब्रह्मरूपेण, क्षरब्रह्म क्षरमने क्षयशील, क्षरब्रह्म अक्षरब्रह्मरूपेण च ब्रह्मरूपेण च प्राप्यते। इपड़ भावरे वर्णना देखिवा को मिले। शिव परमात्म तत्व बोली बहुत जगारे एई उपनिषद जेहेतु शैव दर्शन कथा एठे आरंभ होईचि, परवर्ती सेटा गोटे काश्मीर शैविजिम बोली त माने धीरे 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 एई उपनिषद रे शिव तत्व जाईकि परवर्ती समय रे शैव धर्म हला माने जो शैविजिम बोली गोटे संप्रदाय हला तो एठु जाईचि पिले। परवर्ती समय रे सेटा गोटे फिलोसफी शैव फिलोसफी हेइचि काश्मीर शैविजिम बोली, काश्मीर रे तहा विकसित हेइचि काश्मीर शैविजिम बोली ताको कहगला परवर्ती समय रे हला पूरा गोटे स्पेशल ब्रांच ऑफ नॉलेज सेटा काश्मीर शैविजिम आमर संस्कृत रे भारतीय विद्या रो अध्ययन रे
ଅମୃତାକ୍ଷର ହରହ ବୋଲି କୁହାଯାଇଛି, ମାନେ ଶିବଙ୍କୁ କେବଳ ବେଦର ମନ୍ତ୍ର ମାନଙ୍କରେ ରୁଦ୍ର ବୋଲି କୁହାଯାଇଛି, କୋଉଠି ଶିବ ହର ଏ ଯୋଉ ନାଁ ସବୁ ଅଛି ତାଙ୍କର ନାଁ ତୁମେ ଜାଣିଛ, ଷୋଡ଼ଶ ଅଧ୍ୟାୟ ବାଜସେନୀ ସଂହିତାରେ ଅଛି, ଆମେ ପଢିବା ଆଗକୁ ସେକେଣ୍ଡ ସେମିଷ୍ଟରରେ, ତ ସେଠି କିଛି ନାଁ ତାଙ୍କର ଅଛି, କିନ୍ତୁ ଆମେ ଯୋଉ ରୂପରେ ଶିବଙ୍କର ଯୋଉ ଚିତ୍ର ଆମେ କରୁଛେ ସେଇ ଚିତ୍ର ନାହିଁ ବେଦରେ, ସେଇ ଚିତ୍ର ନାହିଁ। ଶିବ ଜଣେ ଧନୁର୍ଦ୍ଧାରୀ, ଜଟା ଜଟଧାରୀ ଧନୁର୍ଦ୍ଧାରୀ ଜଣେ ଯୋଦ୍ଧା ଭାବରେ ଶିବଙ୍କର ବର୍ଣ୍ଣନା ଅଛି, ଗୋଟେ ଜଙ୍ଗଲୀ ଦେବତା ଏ ପ୍ରକାରର ବର୍ଣ୍ଣନା ଶିବଙ୍କର ରହିଛି ବେଦରେ। କିନ୍ତୁ ପରବର୍ତ୍ତୀ ସମୟରେ ଶିବଙ୍କର ଯୋଉ କ'ଣ ଘୋରାତନୁ ଅଘୋରାତନୁ ବୋଲି କୁହାଯାଇଛି, ଘୋରା ମାନେ ଭୟଙ୍କର ରୂପଧାରୀ କହିଲେ, ଯାହା ମାନେ ନସୃଷ୍ଟି ସଂହାରକାରୀ ଭାବରେ ସେଟା ତାଙ୍କର ଘୋରାତନୁ କହିଲେ, ପ୍ରକୃତରେ ସେଟା ଅଗ୍ନିଙ୍କର ଦୁଇଟା ରୂପ, ଘୋର ରୂପ ଏବଂ ଗୋଟେ କଲ୍ୟାଣକାରୀ ରୂପ। ଶିବଙ୍କର ମଧ୍ୟ ସେ ରୁଦ୍ରଙ୍କୁ ଅଗ୍ନିଙ୍କ ସମକକ୍ଷ କହିକି ଏ ପ୍ରକାର ବର୍ଣ୍ଣନା ଆମର ମନ୍ତ୍ରମାନଙ୍କରେ ଦେଖାଯାଏ, କିନ୍ତୁ ପରବର୍ତ୍ତୀ ସମୟରେ ଦେଖ ଉପନିଷଦରେ ଏଇଠି ଆସିକି, ମାନେ ଅନ୍ୟ ଉପନିଷଦରେ ତ ନାହିଁ, ଏଇ ଉପନିଷଦରେ ତାଙ୍କର ଯୋଉ ଅଘୋରା ରୂପ ବା କଲ୍ୟାଣକାରୀ ରୂପ ସେଇ ରୂପଟାର ପ୍ରାଧାନ୍ୟକୁ ନେଇକି ଶିବଙ୍କର ସ୍ୱରୂପକୁ ବର୍ଣ୍ଣନା କରାଯାଇଛି। ତଥାପି ଶିବ ପୁରାଣ ସମୟରେ ହେଉଛନ୍ତି ସ୍ୱସଂହାରର ଦେବତା ବୋଲି ସେ କଥା ମଧ୍ୟ ରହିଛି। ଅମୃତାକ୍ଷରମ ହରହ ଇତି, ଅମୃତାକ୍ଷରମ ହର ଶବ୍ଦର ଅର୍ଥ କ'ଣ, ହର ଶବ୍ଦର ଅର୍ଥ ଯାହା ସଂସାର ତାପ, ସଂସାର ତାପ ହରତି ସହ ହରହ ଇତି, ହଁ ତ ଅମୃତାକ୍ଷରମ ହରହ ପ୍ରଥମ ଅଧ୍ୟାୟରେ ହିଁ ଅଛି କଥା 1:20 ଇତି, ଅତ୍ର ଶୈବ ଦର୍ଶନସ୍ୟ ପ୍ରାରମ୍ଭ ସଂଜାତ ଅସ୍ତି, ଶୈବ ଦର୍ଶନସ୍ୟ ଦର୍ଶନସ୍ୟ ବୀଜମ ବା ପ୍ରାରମ୍ଭ ବୋଲି ଲେଖ, ପ୍ରାରମ୍ଭ ବା ଉତ୍ସ ପ୍ରାରମ୍ଭ ବର୍ତ୍ତତେ ଲେଖ, ସବୁଠୁ ଭଲ ପ୍ରାରମ୍ଭ ସଂଜାତ ଅସ୍ତି, ପ୍ରାରମ୍ଭ ସଂଜାତ ଅସ୍ତି ହେଲା। ତ ଏଇଭଳି ଭାବରେ ବହୁତ କଥା ଏଠି କୁହାହେଇଛି, ବେଦାନ୍ତ ଦର୍ଶନ, ଶୈବ ଦର୍ଶନ, ସାଂଖ୍ୟ ଦର୍ଶନ, ଯୋଗ ଦର୍ଶନ ଏସବୁ ଏଇ ଉପନିଷଦରେ ରହିଛି, ମାନେ ଭାଷା ଦୃଷ୍ଟିରେ ଉପନିଷଦଟା ପରବର୍ତ୍ତୀ ଉପନିଷଦ ବୋଲି ବୁଝା ପଡ଼ିଯାଉଛି, କିନ୍ତୁ ଆଚାର୍ଯ୍ୟ ଶଙ୍କରଙ୍କର ଭାଷ୍ୟ ଥିବାରୁ ୟାକୁ ଯୋଉ ଆମର ପ୍ରମୁଖ ଉପନିଷଦ ମାନଙ୍କ ଭିତରେ ପରିଗଣନା କରାଯାଇଛି। ଆଉ ପ୍ରମୁଖ ଉପନିଷଦ ମାନଙ୍କ ଭିତରେ ତୁମକୁ 11 ଗଲା 12 କୌଶିତିକ ଉପନିଷଦ ମଧ୍ୟ ଗୋଟେ ପ୍ରମୁଖ ଉପନିଷଦ, କୌଶିତିକ ଉପନିଷଦ କେନ ବେଦେନ ସହ ସମ୍ବନ୍ଧିତ, କୌଶିତକି ଉପନିଷଦ ଋଗ୍ବେଦନ ସହ କଥମ, କାହିଁକି ନା ପିଲେ, ତ ଯୋଉ ଉପନିଷଦର ନାଁ ଆଚାର୍ଯ୍ୟ ଶଙ୍କର ତାଙ୍କର ବ୍ରହ୍ମସୂତ୍ର ଭାଷ୍ୟରେ ନେଇଛନ୍ତି, ସେଇ ସେଇ ଉପନିଷଦକୁ ପ୍ରମୁଖ ଉପନିଷଦ ବୋଲି କୁହାହେଇଛି। ତେବେ ମୁଖ୍ୟତଃ ମାନେ ଛାନ୍ଦୋଗ୍ୟ ଉପନିଷଦକୁ 500 କେତେ ଥର, ମୋର ଥେସିସ୍ରେ ଲେଖିଛି ମନେ ନାହିଁ ଏକ୍ଜାକ୍ଟଲି ପିଲେ କେତେ କେତେ ଥର, କିନ୍ତୁ 500 କେତେ ଥର, ହଁ ବୃହଦାରଣ୍ୟକ ଉପନିଷଦକୁ ସେମିତି 500 କେତେ ଥର କି 600 କେତେ ଥର ସେ କୋଟ୍ କରିଛନ୍ତି ତାଙ୍କର ଭାଷ୍ୟ ଲେଖିଲା ବେଳେ। ଆଉ ଏଇ ଉପନିଷଦ ମାନଙ୍କର ସେମିତି କହିଦଉଛି, ମାନେ କହିଛି ତ ପୁରା ଅଧା କାହିଁ କହିବି, ପୁରା କହିଦିଏ, ସରିବା ଆମର ଏଇ ଉପନିଷଦ କଥା ସରିଲା, ୟୁନିଟ୍ 2 ତ ସରିଲା, ତମ ପାଠ ସରିବ, ପରୀକ୍ଷା ତମର ଲେଟ୍ ଅଛି, ମତେ ଟିକେ 4th ସେମିଷ୍ଟରରେ କନସେନ୍ଟ୍ରେଟ୍ କରିବାକୁ ପଡିବ। ଏଠି ସେ ବହୁତ ଥର କହିଛନ୍ତି, ହଁ କୋଉ କୋଉ ଉପନିଷଦକୁ କେତେ କେତେ ଥର କୋଟ୍ କରିଛନ୍ତି ସେ କଥା କୁହାହେଇଛି, ହଁ ସିଏ କ'ଣ ସେ ଏଠି କୁହାହେଇଛି ଯେ ଏ କଥା କୋଉଠି ବର୍ଣ୍ଣନା ହେଇଛି ନା, ପଲ୍ ଡସନ୍ ଜଣେ ହେଉଛନ୍ତି ଜର୍ମାନ ବିଦ୍ୱାନ, ସେ ଉପନିଷଦର ଫିଲୋସଫି ଅଫ୍ ଦି ଉପନିଷଦ ବୋଲି ବହି ଲେଖିଛନ୍ତି, ସେଇ ବହିରେ ସେ ଏ କଥାର ବିବେଚନା କରିଛନ୍ତି। ତ ଛାନ୍ଦୋଗ୍ୟ ଉପନିଷଦକୁ 809 ପିଲାମାନେ ହେଲା 809 କୋଟ୍ କରିଛନ୍ତି ବ୍ରହ୍ମସୂତ୍ର ଭାଷ୍ୟରେ ଆଚାର୍ଯ୍ୟ ଶଙ୍କର ହେଲା। ବୃହଦାରଣ୍ୟକ ଉପନିଷଦକୁ 565 ଥର, ଆଉ ତୈତରୀ ଉପନିଷଦକୁ 142 ଥର, ମୁଣ୍ଡକ ଉପନିଷଦକୁ 129 ଥର, କଠ ଉପନିଷଦକୁ 103 ଥର, କୌଶିତିକ ଉପନିଷଦକୁ 88 ଥର, ଶ୍ୱେତାଶ୍ୱତ ଉପନିଷଦକୁ 53 ଥର, ପ୍ରଶ୍ନ ଉପନିଷଦକୁ 38 ଥର, ଐତରେୟ ଉପନିଷଦକୁ 22 ଥର, ଜାବାଳ ଉପନିଷଦ ଦେଖ ସତ୍ୟକାମ ଜାବାଳଙ୍କ ଦ୍ୱାରା ଦୃଷ୍ଟ ଯୋଉ ଉପନିଷଦ ତାକୁ ବି ସେ କୋଟ୍ କରିଛନ୍ତି 13 ଥର, ମହାନାରାୟଣ ଉପନିଷଦକୁ 9 ଥର, ଈଶାବାସୀ ଉପନିଷଦକୁ 8 ଥର, ପୈଙ୍ଗି ଉପନିଷଦ ଗୋଟେ ଅଛି, ପୈଙ୍ଗି ଋଷି ଜଣେ ଅଛନ୍ତି ତାଙ୍କ ନାଁର ସେ ଉପନିଷଦ 6 ଥର, କେନ ଉପନିଷଦକୁ 5 ଥର,
ସପୋର୍ଟ କରିଛନ୍ତି, ବୁଝିପାରୁଛ? ତେଣୁ ଆଚାର୍ଯ୍ୟ ଶଙ୍କର ତାଙ୍କର ବ୍ରହ୍ମସୂତ୍ର ଭାଷ୍ୟ ଯେତେବେଳେ ରଚନା କରିଛନ୍ତି, ଏଇ ଉପନିଷଦ ମାନଙ୍କୁ ଏତିକି ଏତିକି ଥର ସେଥିରେ ଉଲ୍ଲେଖ କରିଛନ୍ତି। ତେଣୁ କୌଶିକ ଉପନିଷଦକୁ ଯେହେତୁ ଆଚାର୍ଯ୍ୟ ଶଙ୍କର 88 ଥର କୋଟ କରିଛନ୍ତି, ତେଣୁ ଏ ବି ଗୋଟେ ପ୍ରମୁଖ ଉପନିଷଦ, ଯେହେତୁ ଋଗ୍ବେଦର ଉପନିଷଦ ଏବଂ ଏକ ପ୍ରାଚୀନ ଉପନିଷଦ, ସେଥିପାଇଁ ଆକୁ ମଧ୍ୟ ଗୋଟେ ପ୍ରାଚୀନ ମାନେ ଉପନିଷଦ ମୁଖ୍ୟ ଉପନିଷଦ ମାନଙ୍କ ଭିତରେ ନିଆଯାଉଛି। ଆଚ୍ଛା, ତେଣୁ କୌଶିକ ଉପନିଷଦ ସାଂଖ୍ୟାୟନ ଆରଣ୍ୟକର ଯେଉଁ 4 ଅଧ୍ୟାୟ ଅଛି, 4 ଅଧ୍ୟାୟ କହିଲେ 3ରୁ 6ଷ୍ଠ ଅଧ୍ୟାୟ, 3ୟ 4ର୍ଥ 5ମ 6ଷ୍ଠ, ଏଇ ଯେଉଁ 4 ଅଧ୍ୟାୟ ଆକୁ ଆମେ କୌଶିକ ଉପନିଷଦ ବୋଲି କହୁଛେ। ସେ କଥା ଲେଖିବା, ସାଂଖ୍ୟାୟନ ଆରଣ୍ୟକସ୍ୟ, ସାଂଖ୍ୟାୟନ ଆରଣ୍ୟକସ୍ୟ, ଆରଣ୍ୟକସ୍ୟ 3ୟ ଅଧ୍ୟାୟ 6ଷ୍ଠ ଅଧ୍ୟାୟ ପର୍ଯ୍ୟନ୍ତମ୍, 3ୟ ଅଧ୍ୟାୟ 6ଷ୍ଠ ଅଧ୍ୟାୟ ପର୍ଯ୍ୟନ୍ତମ୍, 6ଷ୍ଠ ଅଧ୍ୟାୟ ପର୍ଯ୍ୟନ୍ତମ୍, 6ଷ୍ଠ ଅଧ୍ୟାୟ ପର୍ଯ୍ୟନ୍ତମ୍ କୌଶିକ ଉପନିଷଦ ଦେଇଥିଲେ। କହିଥିଲି ତୁମକୁ ସେତେବେଳେ ପଢ଼େଇଲା ବେଳେ ଯେ କୌଶିକ ଏବଂ ସାଂଖ୍ୟାୟନ ଗୁରୁ ଶିଷ୍ୟ ଅଟନ୍ତି। ତେଣୁ ସାଂଖ୍ୟାୟନ ଉପନିଷଦ ହଉ କି କୌଶିକ ଉପନିଷଦ ହଉ, ତ ସେଇଟା ଗୋଟେ ହେଲା ଗୁରୁ ଶିଷ୍ୟଙ୍କର ସେତିକି ସାମରସ୍ୟ ବା ସାମଞ୍ଜସ୍ୟ ଥିଲା ଯେ ସେଥିପାଇଁ ସେମାନଙ୍କ ଭିତରେ କେବେ କଥା ଉଠି ନାହିଁ କେତେବେଳେ ଏହାକୁ କୌଶିକ କେତେବେଳେ ସାଂଖ୍ୟାୟନ। ଆମେ କୌଶିକ ନାଁରେ ବେଶୀ ଜାଣିଛେ, କୌଶିକ ଉପନିଷଦ ଇତି ଉଚ୍ଚତେ, କୌଶିକ ଉପନିଷଦ ଉପନିଷଦ ଇତି ଉଚ୍ଚତେ। କୌଶିକ ଉପନିଷଦ ବୋଲି କୁହାଯାଏ। ତ ପ୍ରଜ୍ଞା ଦ୍ୱାରା ଏଇ ପ୍ରଜ୍ଞା, ପ୍ରଜ୍ଞା କହିଲେ ଆମର ମେଧା ଶକ୍ତି, ପ୍ରଜ୍ଞା କହିଲେ ପ୍ରଜ୍ଞୟା ଏବ ଜୀବଃ ବା ଜୀବାତ୍ମା, ପ୍ରଜ୍ଞାୟା ଏବ ଜୀବଃ କର, ଆତ୍ମା ତ ସବୁବେଳେ କଣ ନିତ୍ୟ ଶୁଦ୍ଧ ବୁଦ୍ଧ ଚେତନ ଅଟନ୍ତି। ତେଣୁ ଜୀବ ଯେଉଁଥିରେ ଆତ୍ମା ଆସିକି ପଶିଛି, ଆତ୍ମା ପଶିଲାରୁ ଯିଏ ଚଳକ୍ଷମ ହଉଛି, ପ୍ରଜ୍ଞାୟା ଏବ ଜୀବ ବିବିଧ ଲୋକାନି ଭ୍ରମିତ୍ୱା, ବିବିଧ ଲୋକାନ ଭ୍ରମିତ୍ୱା, ଲୋକାନ ଭ୍ରମିତ୍ୱା, ବିବିଧ ଲୋକାନ ଭ୍ରମିତ୍ୱା ଏବ ସ୍ୱସ୍ୟ ସାଧନୟା, ସ୍ୱସ୍ୟ ସାଧନୟା ବ୍ରହ୍ମଲୋକଂ ପ୍ରବିଶତି, ବ୍ରହ୍ମଲୋକଂ ପ୍ରବିଶତି, ବ୍ରହ୍ମଲୋକଂ ପ୍ରବିଶ୍ୟତି। ଅସ୍ୟାମ ଅପି ଉପନି ପ୍ରାଣସ୍ୟ ଜ୍ୟେଷ୍ଠତ୍ୱ ଶ୍ରେଷ୍ଠତ୍ୱ ବିଷୟ ଅପି ବର୍ଣ୍ଣିତମ ଅସ୍ତି, ଅସ୍ୟାମ ଉପନିଷଦି ଅପି ଉପନିଷଦି ଅପି ପ୍ରାଣସ୍ୟ ଜ୍ୟେଷ୍ଠତ୍ୱଂ ପ୍ରାଣସ୍ୟ ଜ୍ୟେଷ୍ଠତ୍ୱଂ ଶ୍ରେଷ୍ଠତ୍ୱଂ ବର୍ଣ୍ଣିତମ ଅସ୍ତି, ଜ୍ୟେଷ୍ଠତ୍ୱଂ ଶ୍ରେଷ୍ଠତ୍ୱଂ ବର୍ଣ୍ଣିତମ ଅସ୍ତି ହେଲା। ପ୍ରାଣର ଜ୍ୟେଷ୍ଠତ୍ୱ ଶ୍ରେଷ୍ଠତା ବିଷୟରେ ଏଠି ବି କୁହାଯାଇଛି, ପ୍ରାଣ ଏବ ବ୍ରହ୍ମ ଇତି ଏ କଥା ବି ଏଠି କୁହାଯାଇଛି, ପ୍ରାଣ ଏବ ବ୍ରହ୍ମ ଇତି ବର୍ଣ୍ଣନ ଅବାପ୍ୟତେ, ପ୍ରାଣ ଏବ ବ୍ରହ୍ମ ଇତି ବର୍ଣ୍ଣନ ଅବାପ୍ୟତେ। ହଁନା, ଇନ୍ଦ୍ରଙ୍କ ପାଖକୁ ରାଜା ପ୍ରତର୍ଦନ ଉପଦେଶ ପାଇଁ ଯାଇଛନ୍ତି, ସେ କଥା ବି ଏଠି କୁହାଯାଇଛି। ତ ସନ୍ଧ୍ୟା ବନ୍ଦନ ବିଷୟରେ ବି କୁହାଯାଇଛି, ସନ୍ଧ୍ୟାବନ୍ଦନ ବିଷୟ ପୁନଃ ଇନ୍ଦ୍ରସ୍ୟ ସମୀପେ ରାଜ୍ଞଃ ପ୍ରତର୍ଦନସ୍ୟ ପ୍ରତର୍ଦନସ୍ୟ ଉପଦେଶପ୍ରାପ୍ତିଃ ଉପଦେଶ ପ୍ରାପ୍ତିହି
उपदेश प्राप्ति ही प्राणस्य अवस्थानेन प्राणेन एव मनुष्यस्य आयु निर्धारणम् प्राणेन एव मनुष्यस्य जत दिन जे अछि सत दिन जे आयु अछि मनुष्यस्य आयुषः निर्धारणम् आयुष शब्द नहीं के आयुषः निर्धारणम् निर्धारणम् एवं रूपेण अत्र आत्मज्ञान वर्णनम् च आत्मज्ञान वर्णनम् च वर्तते वर्णनम् च वर्तते हला तो इतकी होती पिले उपनिषद साहित्य आउ उपनिषद हमारो मैत्रायणी उपनिषद गोटे उपनिषद अच्छे से भी प्रसिद्ध कहीं कि ना मैत्रायणी उपनिषद परवर्ती समय रे मैत्रायणी उपनिषद केन वेदेन से संबंधित इति वक्तुम शक्नुवन्ति वा मैत्रायणी उपनिषद कृष्ण यजुर्वेद सोभनम वेरी गुड सो कृष्ण यजुर्वेद से संबंधित मैत्रायणी उपनिषद रे जोग दर्शन रे तथ्य आहुरी आहुरी स्पष्ट होई छि बहुत सुंदर भाव रे मैत्रायणी उपनिषद रे को सांख्य दर्शन अछि जोग दर्शन अछि सांख्य दर्शन अछि निश्चित भाव रे रहिबो जोगर 6टा अंग एथिरे कहै छै जोगर अष्टांग बोली तुमे जानि छै जम नियम आसन प्राणायाम प्रत्याहार ध्यान धारणा समाधि 8टा बोली जानि छै किंतु 6टा कहै छै हला सर्वप्रथमे जोग दर्शन रे विकसित रूप दि प्राण हे निरे पिले प्राणेन जगह रे 8टा पूरा हे जाय छै सेटा आकार करिवो अच्छा तेणु मैत्रायणी उपनिषद मु 11टा परे एटा कोसि तको 12 नंबर 13 नंबर रे लेख मैत्रायणी उपनिषद बोली मैत्रायणी उपनिषद संधि हे जीव उपनिषद मैत्रायणी उपनिषद लेखिबो जे कृष्ण यजुर्वेद ने सह संबंधित अत्र सांख्य योग दर्शन यो हो सांख्य योग दर्शन यो हो वर्णनम् अवाप्यते योगदर्शनस्य विकसितं रूपं योगदर्शनस्य विकसितं रूपं रूपं प्रथमवारं अत्रैव दृश्यते अत्रैव दृश्यते योगस्य षडंगानां विषये अत्र उल्लेखः अस्ति उल्लेखोस्ति अत्र उल्लेखोस्ति हाँ जथा तथा कौन कौन से षडंग कहुची से तर्क कौन गोटे अच्छे से मानने प्राणायाम ठीक स्टार्ट हाँ उल्लेख अस्त पूर्णच्छेद कर दिए लेखा ना मोर भी मन ना हठ जोग कहले कि कठिन ना हठ कहले हठ मानने तुम जो साधनार जो आश्रम ताको हठ बोली कहुई तुम्हें शरीर को नियंत्रण शरीर मन प्राण इंद्रिय मान को नियंत्रण करके रख से हठ बोली कहुई हठटा को आ बहुत सुंदर सेन्स कहुई ह ह मानने हंस हंस कहले जीवात्मा ठ ठ मान से एकाग्रता करटा को हठ बोली कहुई हठ जोग प्रदीपिका आत्मा राम पंचदश शतक पंचदश शतक से तार जो से जो दर्शन से गोटे जोग दर्शन ग्रंथ से जो कथा सब वर्णना है तार भित्ति ये मैत्रायण उपनिषद देखा मिले हठ योग से भित्ति ही अभी हठ योग से बीजम हठ योग से बीजम अत्र वर्णितमस्ती बीजम अत्र संप्राप्यते संप्राप्यते बहुत सुंदर सुंदर वाक्य सब अच्छे पे जथा विद्वान पाप पुण्य विधुया जे विद्वान विद्वान कहले जे समस्त कथा को जानी
पाप पुण्य को से धौत करदेव ना पाप ना पुण्य तार ऊर्ध को जीवा को से एक कहा जाए समान वाक्य किंतु मुंडक उपनिषद भी अच्छी पुणी शब्द ब्रह्मणे निष्णात पर ब्रह्माधिगछति हाँ शब्द ब्रह्मरे शब्द ब्रह्म कहले वेद मान आम जो शब्द कहले आम वेद शास्त्र शास्त्र मान जन निष्णात हेले जाए कि से पर ब्रह्म से ब्रह्म पाखक जापर ये भी ब्रह्म स्वरूप ये जो विद्या पाठ भी ब्रह्म स्वरूप से निष्णात हेले जन जाए कि पर ब्रह्म को प्राप्त करपर ए वाक्य मध्य तुम्हारे अन्यत्र अच्छी मुंडक उपनिषद मध्य अच्छी हाँ नहीं ब्रह्मबिंदु मैत्रायण उपनिषद वाक्य ब्रह्मबिंदु उपनिषद अच्छी जदा पंचावतिष्ठन्ते एटा गोटे वाक्य कठोपनिषद वाक्य अच्छी सर्व मम एव सबकिछि मोर मोर कहले आत्मार तो सेटा बृहदारण्यक उपनिषद कथा एठी अच्छी कहवाक गले से सब उपनिषद सार एठी एठी कहा जाइछि बोली एठी कहिबा आउ गोटे वाक्य कहा हैछि अस्य उपनिषद प्रसिद्ध वाक्य मन एव मनुष्याणम वाक्य तो नुहे श्लोक मन एव मनुष्याणम कारण बंध मोक्षयोः हैला मन ही मनुष्य बंधन बा मोक्षर कारण अटे ये जो कथा कहा जाइछि मन एवं मन मन जहाँ लिखाई से कहे वैसर्ग अच्छी ये अच्छी कटि जाइए मन एवं मनुष्याणम कारण बंध मोक्षयो कारण बंध मोक्षयो मोक्षयो इति प्रसिद्ध श्लोकांश प्रसिद्ध एटी समस्त अन्य को उपनिषद बोली कहते बट यही उपनिषद सेटा षष्ठ अध्याय अच्छे श्लोकांश उपनिषद अस्याह उपनिषद इति है ना यही उपनिषद रे कथा कह जाइछि तापर आ गोटे रहिला पिले तुमको तेरह कहली चौदह चौदह को मो मोर ये प्रमुख उपनिषद बोली ग्रहण करना ये चौदह टू ही मुख्य भाव में आउ जो पैंगी कथा से अति कम अल्प संख्यार नहीं गोटे महानारायण उपनिषद ए महानारायण उपनिषद मेधा सूक्त अच्छे बहुत सुंदर पे शुण के महानारायणोपनिषद महा तुम इंटरनेट रु शुण मेधा सूक्त महानारायण उपनिषद दीटा अच्छी गोटे अथर्वेद अच्छी आ गए ये महानारायण उपनिषद अच्छे यहाँ बेस सुंदर लगे तुमको भल भी लगे तो महानारायण उपनिषद ये भी विभिन्न उपनिषद सार को ये संग्रह कराई एटा गोटे किसी स्वतंत्र उपनिषद नुहे बोली कहा हूँ ते महानारायण उपनिषद तुमको कही आम पढ़ला बेले पढ़ी तैतरी आरण्यकर जो अंतिम प्रपाठक तैतरी आरण्यक दस दसटा प्रपाठक अच्छी तार दसटा प्रपाठक छः सात आठ नौ है तैतरी उपनिषद आउ अंतिम दस नंबरटा हूँ महानारायण उपनिषद एक आम पढ़ीचे हाँ तैतरी उपनिषद तैतरी आरण्यक दसम प्रपाठक दसम प्रपाठक महानारायण उपनिषदिति महानारायणोपनिषदिति एक मन रख महानारायण उपनिषदिति हाँ एथेरे परवर्ती समय मानने मैंने भाव ये उपनिषद बहुत परवर्ती कहीं एथेरे जो मानने जो कथा सब अच्छी जथा वेदांत विषय अच्छी सन्यास विषय अच्छी दुर्गा नारायण महादेव दंती दंती कहले किए दंती होंगे गणेश है गरुड़ एम विषय जो कथा कहुची तो ये सब देवता मान कनसेप्ट धीरे धीरे वैदिक सभ्यतार अग्रगति में यह सब कथा आसी वेदर मूलतः संहिता भाग में मंत्र भाग में एत कथ ना ये सब कथ ना दुर्गा ना दुर्गा तो बहुत पर कथा दुर्गा कौ आसिले ए सब परवर्त समय यूब कथार जना पड़े अत्र वेदांत दर्शन वेदांत दर्शन से दुर्गायाः नारायणस्य नारायण शब्द भी पछरे आसी वैदिक शब्द नुहे कहवाक गले उपनिषद सीना आसी महादेव भी तुम ओरिजिनल वेद तुम्हें पाइबन महादेवस्य दंतिनः दंती होंगे गणेश भी तुम गणेश तो मूल रहा दंतिनः गरुडस्य
गरुड भी बहुत पछे अरिष्ट नेमि को हमें गरुड बोली कहूचे गरुडस्य इतीतेसाम वर्णनात् उपनिषद इयम् अर्वाचीना इति प्रतिभाति अर्वाचीना इति प्रतिभाति पछेला इतिगिथाओ जस्मात् परम जस्मात् परम ना परमस्ति किंचित् जस्मात् ना जस्मात् नाणियोन जे जेयोस्ति किंचित् माने जहां परे किछि नाही जहां ठारो बड़ किछि नाही कि छोटो किछि नाही वृक्ष एव स्तबधो दिवितिष्ठति एकः वृक्ष वलिया स्तंभ माने धीर ध्रुव है कि जो तत्व रहिछि से ही परम पुरुष बोले तुम्हें बुझ हाँ तापरे जो नहीं गोटे आमर सत्यासत उपनिषद थिला गोटे बहुत सुंदर वाक्य तुम कहिया को भूली गले तुम्हें देखिबो श्रणवंत विश्व अमृतस्य पुत्राः आई धामानि दिव्यानि तस्थुः वेदाः मेनं पुरुषं महान्तम् आदित्यवर्णः तमसः परस्तात् तमेव विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते अयनाय श्रणवंत विश्व अमृतस्य पुत्राः बोली सेठी को विश्व मैने सर्वे सर्वे अमृतस्य पत्वाः पुत्राः करण प्रसारणं कृत्वा श्रणवंतु कण कह श्रणवंतु ना आई धामानि दिव्यानि तस्तु समस्त धाम दिव्य अटे दिव्यानि तस्तु वेदाः मेतं पुरुषं महान्तं एहि महान पुरुषं को मो जानिछि हां पुरुष आदित्य वर्ण तमश परस्ता आदित्यंकर मंडल परे जो परम पुरुष विद्यमान मुझे जाणी हाँ मान आदित्य मंडल परे पथिबा परम पुरुष आदित्य मंडल परे थिबा तत्व ही परम पुरुष बोली मुझे जाणी ताहांको जाने कि तुम मृत्यु लोक को पार कर एवं तुम्हें नान्य पंथा विद्यत अयनाय अयनाय नाम गमनाय गमनाय अन्यत गमनाय मान ए संसार सागर को पार करके जीवार अन्य कौनसी बाट नहीं तांको जानिबा ही एकमात्र बाट ए कथा को एठी कहा जाय छी बहु कथा बहुत सुंदर सुंदर कथा एथरे कहा जाय छी सुंदर वाक्य सब रही छी सत्येन वायुः आवाति सत्येन आदित्य रोचते एटा होचे महानारायण उपनिषद वाक्य माने सत्य द्वारा वायु बहुचि सत्य द्वारा आदित्य दीप्ति प्रदान करुछंती सत्यं वाचः प्रतिष्ठा वाणी का प्रतिष्ठा होचे सत्य सत्ये सर्वं प्रतिष्ठितम एवं सत्य रे सब किछि प्रतिष्ठित अटे तो एई कथार सत्यस्य महत्वं अत्र प्रतिपादितम अस्ति सत्यस्य महत्वम एक कथा कहि कि हमार आज क्लास बंद करिबा महत्वम प्रति महत्वम अत्र प्रतिपादितमस्ति यथा कोटेशन भाबरे किछि लेखिनो लेख सत्येन वायुः आवाति वायुः आवाति आ समन्तात् बाति आवाति सत्येन आदित्यः रोचते दिवि दिवि नाम द्युलोके रोचते नाम प्रकाशते दिवि सत्यं वाचः प्रतिष्ठा वाणी प्रतिष्ठा होती सत्य जो सत कहुवा समस्ते विश्वास करेंगे ना कि सामान्य एवं विशेष भाव में सर्वत्र प्रजुज्य सर्व प्रतिष्ठितम तस्मात् सत्यम परमं वदन्ति सत्यमे सत्य को परम तत्व बोली कह जाए तस्मात् सत्यम परमं वदन्ति परमं वदन्ति हला बुझेला तो एभली भाव रे आमे 14टा उपनिषद विषय रे पढिले तुमरो परीक्षा रे आरे भितरो निश्चित भाव रे आसीबो मल्ली मोर आशा तेनो आमरो द्वितीय सेकंड यूनिट इठी सरिला आमर ए पाठ तो बहुत बहुत लंबा कारण हिस्ट्री रे आमर वैदिक हिस्ट्री कहले वेदर साहित्य वैदिक वाङ्मय अत्यंत विशाल म तो कहिबी एतिकी बहु विशाल साहित्य तापरे अरे आउरे वेद भाष्यकार अछि रे एथेरे आउरे वेद भाष्यकार मो शीघ्र शीघ्र पढ़ी कि सारी देबी एवं तापरे वेदर व्याख्या पद्धति को जीवा वेदांग साहित्य भाष्यकार कम समय रे सरिबो एवं वेदर व्याख्या पद्धति आसिले जे कि थर्ड यूनिट हबो
ଏଇଟା ବେଦର ସେକେଣ୍ଡ ୟୁନିଟ୍ର କ ସରିଲା, ଭାବ କେତେ ସମୟ ଲାଗିଲା ଆମକୁ ଗୋଟି ଗୋଟି କରିକି ବେଦର ସାହିତ୍ୟମାନଙ୍କୁ ଜାଣିବା ପାଇଁ। ତାପରେ ବେଦାଙ୍ଗ ସାହିତ୍ୟ ସେମିତି ବହୁତ ସମୟ ଯିବ, ଶିକ୍ଷା, ଆକଳ୍ପ, ବ୍ୟାକରଣ, ନିରୁକ୍ତ, ଛନ୍ଦ, ଜ୍ୟୋତିଷ, ଏତିକି କଥା ଗୋଟି ଗୋଟିକି ପଢ଼ିବା ପାଇଁ ବହୁତ ସମୟ ଯିବ। ବୈଦିକ ଦେବତା, ବୈଦିକ ଦର୍ଶନ ବେଶୀ ସମୟ ଲାଗିବନି, ତାକୁ ଯେମିତି ଯେମିତି ହଉ ଆମେ ସାରିବା।